श्रीदेवा शिवशक्त्यैकरूपिणी ललिताम्बिका एवं श्रीललिता देव्या नाम्नां सहस्रकं जगुः इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीवभागवते श्रीललिता रहस्यनाम सहस्रस्तोत्रकथनं नाम द्वितीयोऽध्यायः। सर्वं श्रीललिता वरदेवतार्पणमस्तु। नाम सहस्रं घटितं चेकटोत्सव रहस्यानां रहस्यं च ललिता प्रीतिदायकं सर्वमृत्युशमनं कालमृत्युनिवारणं सर्वजयातिशमनं दीर्घायुष्यप्रदायकम् अनेक संकटसंसोक्तं न भूतं न भविष्यति सर्वरोगप्रशमनं सर्वसम्पत्प्रवर्धनं पुत्रप्रथमपुत्राणां पुरुषार्थप्रदायकम् इदं विशेषाच्चिन्तनं प्रीतिदायकं जपे नित्यं प्रयत्नेन ललितोपासनकरः प्रातस्नात्वाभिधानेन संध्याकर्मसमाप्य च योगमायाय विद्महे वासवीदेव्यै च धीमहि तन्नो प्रज्ञः प्रचोदयात्। ॐ योगमायाय विद्महे वासवीदेव्यै च धीमहि तन्नो प्रज्ञः प्रचोदयात्। ॐ योगमायाय विद्महे वासवीदेव्यै च धीमहि तन्नो प्रज्ञः प्रचोदयात्। गंगा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता